श्रीमन्नारायणीयं दशकम् आर विराज स्वरूपम् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोविन्दनाम संकीर्तनम् एवं चतुर्दश जगन्मयतां गतस्य पातालमीश तव पादतलं वदन्ति पादोद्वदेशमपि देवरसातलं ते गुल्पद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमतोसुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे क्षोणीतलं जगनमम्बरमङ्गनाभिः वक्षस्थचक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु पालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरपि अन्यैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वरविश्वकन्द चन्दांसि केशव घनास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽस्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन्नदरोतरोष्टौ तारागणाश्च रदनाशमनश्च दंश्रा मायाविलासहसितं स्वसितं समीरो जिह्वाजलं वचनमीशकुन्तपङ्क्तिः सिद्धादयस्वरणघनामुकरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्मदेवः पृष्टं त्वधर्म इह देव मनःसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कक्षीसमुद्रनिवहावसनं तु सन्ध्ये शेपप्रजापतिरसो वृषनौ च मित्रः श्रोणीस्थलं मृगगणापदयोर्नकास्ते हस्त्युष्ट्रसैन्दवमुखागमनं तु कालः विप्रादिवर्णभवनं वदनाब्जबाहु चारुरुयुग्मचरणं करुणाम्बुधेते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणो अस्ति कुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोम जीयादितं वपुरनिर्वचनीयमीशा ईदृग्जगन्मय वपुस्तव कर्मबाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्दा